नमः सर्वेभ्यः। अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। अस्माकं विषयः अस्ति नै समासः, नै प्रभृतयः इति। तत्र नै समासः कुसमासः दृष्टः, इदानीं गतिसमासः जायमानः अस्ति। कुगतिप्रादयः इत्यनेन गतिसंज्ञकानां कृदन्तप्रातिपदिकेन सह समासः भवति। अयं समासः गतिसमासः। तर्हि गतिसंज्ञा कुत्र भवति इति अस्माभिः ज्ञातव्या। अतः गतिसमासे प्राधान्येन एव दृश्यन्ते, परन्तु अन्यत्रापि गतिसंज्ञा जायते। कुत्र इति चेत् ऊर्यादिच्वीदाचश्च इति सूत्रम् अस्माभिः दृष्टम्। ऊर्यादिगणे ये शब्दाः सन्ति, उररीकृत्य, ऊरीकृत्य इत्यादयः। अनन्तरं स्वीप्रत्ययान्तः शब्दः, अशुक्लं शुक्लं कृत्वा, शुक्लीकृत्य प्रत्ययान्तशब्दः, यत्र अव्यक्तानुकरणवाची शब्दः यस्मिन् अच्द्वयं वर्तते, तादृशस्य अपि तत्र गतिसंज्ञा डाजन्तस्य गतिसंज्ञा भवति। तर्हि डाजन्तस्य कृदन्तेन सह पटपटाकृत्य, धमधमाकृत्य इत्यादयः। अपि च तत्र इतोपि सूत्राणि सन्ति यैः गतिसंज्ञा जायते। तर्हि तत्र प्रथमतया अस्माभिः दृष्टं सूत्रम् अनुकरणं चानीति परम् इति सूत्रम् अस्माभिः दृष्टम्। अनुकरणं चानीति परम्। अनुकरणवाची शब्दः यः वर्तते तस्य क्रियायोगे गतिसंज्ञा भवति अनिति परम्। तर्हि अत्र अच्वर्णद्वयम् अस्ति इति तत्सर्वं नास्ति। अच्वर्णद्वयम् अस्ति चेत् दाच् प्रत्ययः भवति, अत्र तादृशं नास्ति। अनुकरणवाची शब्दः अस्ति इत्युक्ते कश्चन ध्वनिः अस्ति, तस्य अनुकरणं कश्चन करोति, तर्हि तादृशस्य क्रियायोगे गतिसंज्ञा भवति अनिति परम् इति शब्दः परं नास्ति चेत्। यथा काट्कृत्य, सत्कृत्य एवं रीत्या उदाहरणानि भवितुम् अर्हन्ति। तर्हि ततः अग्रे अस्माभिः दृष्टम् आदर अनादरयोः सरसति इति सत् असत् इति शब्दद्वयं। सत् शब्दस्य आदरार्थः यदा भवति, असत् शब्दस्य अनादरार्थः यदा भवति, अनयोः क्रियायोगे गतिसंज्ञा भवति सत् सद् असत् इति। सत्कृत्वा सत्कृत्य, असत्कृत्वा असत्कृत्य इति उदाहरणद्वयम्। तदनन्तरं भूषणे अलम् इति सूत्रेण भूषणार्थे यः अलम् इति शब्दः अस्ति तस्य क्रियायोगे गतिसंज्ञा भवति। अलम् शब्दस्य बहवः अर्थाः सन्ति। वस्तुतः तत्र यदा भूषणम् इति अर्थः भवति तदानीमेव क्रियायोगे गतिसंज्ञा भवति। यथा अलं कृत्वा इति अस्ति चेत् अलङ्कृत्य इति एकः समासः। अलङ्कृत्य इत्युक्ते अत्र सर्वत्र ल्यबन्तमेव दृश्यते इति कृत्वा केवलं ल्यबन्तस्तरे एव भवति इति नास्ति, अन्यत्रापि भवितुमर्हति। अलङ्कृतः इति अपि भवितुमर्हति। अत्र केवलं ल्यबन्तस्य उदाहरणं व्याख्यानेषु उदाहरणानि दीयन्ते इति कृत्वा तदेव अस्माभिः स्वीकृतम्। अनन्तरम् अन्तरपरिग्रहे इति अस्ति। अपरिग्रहार्थे अन्तर्शब्दस्य क्रियायोगे गतिसंज्ञा भवति। तर्हि परिग्रहः नाम स्वीकरणम् इति अर्थः। स्वीकरणभिन्नार्थे अन्तर्शब्दस्य मध्ये इति अर्थः यदा भवति तदानीं क्रियायोगे गतिसंज्ञा भवति। स्वीकरणम् इति अर्थः अस्ति चेत् गतिसंज्ञा न भवति, ल्यबादेशः अपि न भवति, समासः गतिसमासः अपि न भवति। यथा मध्ये हत्वा इत्यत्र अन्तर्हत्य गृहं गतः, अन्तर्हत्य इत्यत्र मध्ये हत्वा, शरीरस्य मध्यभागे हत्वा गृहं गतः इति तादृशार्थे अन्तर्हत्य इति समासः। अत्र कृबु अस्ति इति योगः नास्ति, हन् धातोः योगः एव भवति। यतोहि अपरिग्रहार्थः कृबु अस् इत्येतैः धातुभिः न भवति। अन्तर् अपरिग्रहे सूत्रं। तत्पश्चात् कणे मनसि श्रद्धा प्रतिघाते इति अस्ति। कणे इति सप्तम्यन्तं प्रतिरूपकं
निपातः अस्ति कणे इति शब्दः अभिलाषा अतिशये वर्तते इत्युक्ते सम्पूर्णतया इच्छायाः पूर्तिः इच्छायाः तृप्तिः एव श्रद्धाप्रतिघातः कणे इति शब्दस्य तादृशः अर्थः अनन्तरं कस्यचित् ध्वनिः अनन्तरं मनस्थितिः मनः इति शब्दस्य अपि तादृश अर्थः सम्पूर्णतया इच्छायाः तृप्तिः इत्यस्मिन् अर्थे गतिसंज्ञा क्रियायोगे गतिसंज्ञा भवति मनस्थितिः अत्र निपातः अस्ति न अत्र न क्षम्यताम् अत्र मनस् इत्यस्य अव्ययं नास्ति मनः इति शब्दः अव्ययं नास्ति तथापि तत्र अभिलाषायाः पूर्तिः अभिलाषायाः निवृत्तिः इत्यस्मिन् अर्थे तस्य क्रियायोगे गतिसंज्ञा भवति अस्तु इति तत्र कणे हत्य पयः पिबति इत्युक्ते कणे हत्य इत्युक्ते तत्र हननक्रिया इति नास्ति कणे हत्य इत्युक्ते अभिलाषायाः तृप्तिपर्यन्तं पयः पिबति इति इत्युक्ते यावत् इष्टं तावत् पूर्णतया पिबति यथेच्छं पिबति इति अर्थः यथेच्छं पयः पिबति अभिलाषायाः निवृत्तिः यावत् तावत् पयः पिबति इति कणे हत्य इति समासः अस्ति परन्तु कणे हत्वा गतः इत्यत्र कणे इति तत्र तण्डुलस्य कणं विदार्य गतः इत्यत्र तु इच्छायाः तृप्तिः नास्ति इति अर्थः नास्ति इच्छायाः निवृत्तिः इति तृप्तिपर्यन्तम् इति नास्ति खलु इति कृत्वा तत्र समासः नास्ति केवलं तत्र त्वाप्रत्ययः एव दृश्यते एवमेव मनोहत्य पयः पिबति मनोहत्य पयः पिबति इत्युक्ते तृप्तिपर्यन्तं पयः पिबति इत्यर्थः मनोहत्य इति रूपं कणे हत्य मनोहत्य इति अस्ति तर्हि इदानीम् अग्रिमं सूत्रमस्ति पुरोव्ययम् इत्युक्ते अत्र एतानि यानि सूत्राणि दृष्टानि तत्र वाक्यानि कोऽपि वाक्यानि वक्तुमिच्छति वा अग्रिमकक्षायां वदामः भगिनि अधुना तु झटिति मनसि न स्फुरति ओके ओके न कोऽपि वक्तुमिच्छति चेत् जन्मदिने मनोहत्य अहं पयः पीतवती किं पुनः मम जन्मदिने मनोहत्य अहं पायसं पीतवती इति पायसं पीतवती वा समीचीनं मनोहत्य पायसं पीतवती ओके ओके समीचीनं बहु समीचीनं अन्य कोऽपि वक्तुमिच्छति वा इत्युक्ते अत्र कानि समस्तपदानि विवाहे अलङ्कृत्य गतवती ओके सम्यक् सूत्रे अलङ्कृत्य गतवती समीचीनं भगिनी तत्र संज्ञं भवति द्वयोः भेदः अस्ति वा तत्र एकस्मिन् सूत्रे संज्ञं पदम् इति भवति वा अनुकरणं च अनीतिपरम् इत्यस्मिन् सूत्रे अनुकरणम् अनीतिपरं क्रियायोगे गतिसंज्ञं भवति इति उक्तं गतिसंज्ञा भवति वा गतिसंज्ञं भवति वा इति मम न गतिसंज्ञम् इति वयं वदामः चेत् तत्र बहुव्रीहिसमासः गतिसंज्ञा यस्य सः इति गतिसंज्ञम् अनुकरणम् इति यः शब्दः सः शब्दः गतिसंज्ञः भवति अथवा अनुकरणम् इति पदं गतिसंज्ञं भवति ओ एवम् अस्तु अस्तु बहुव्रीहिसमासः विवक्षितः अस्तु अस्तु परन्तु गतिसंज्ञा भवति इति अपि वक्तुं शक्नुमः किल अनुकरणम् अनितिपरं सत्यम् अस्माकम् इच्छा अस्तु संज्ञा भवति इति वदतु अथवा गतिसंज्ञा भवति इति वदति चेत्
अनिति इति शब्दस्य अनितिपरं क्रियायोगे तस्य गतिसंज्ञा भवति इति वक्तव्यम् अनुकरणम् अनितिपर न श्रूयते न अनुकरणम् अनितिपरं क्रियायोगे गतिसंज्ञा भवति इति न वक्तुं शक्यते किमर्थं वक्तुं न शक्यते भगिनि न अनुकरणं गतिसंज्ञा भवति इति नास्ति खलु अनुकरणम् इति शब्दस्य गतिसंज्ञा भवति इति वक्तव्यम् ओ अस्तु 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 बहुव्रीहितमस्ति अत्र तु अनुकरणम् अनितिपरं क्रियायोगे गतिसंज्ञं भवति इति गतिसंज्ञम् इति अनुकरणं शब्दस्य विशेषणमस्ति अनुकरणं पदस्य विशेषणमस्ति हा अवगतम् धन्यवादः यदि गतिसंज्ञा भवति इति वक्तव्यं चेत् अनुकरणम् अनितिपरम् अनुकरणम् इति शब्दस्य अनितिपरं क्रियायोगे गतिसंज्ञा भवति इति वक्तव्यम् ओके अस्तु समीचीनम् एकं वाक्यं भगिनि परीक्षायाः अनन्तरं विरामदिनेषु अहं मनोहत्य अथवा कणेहत्य स्वपितवती सम्यक् इत्युक्ते अस्माकम् अत्र यानि पदानि सन्ति तेषु तत्र मनोहत्य कणेहत्य इति अस्माकम् इच्छा अस्ति इति भाति आम् सम्यक् अत्र पुत्रस्य विवाहे मनोहत्य पानीपुरी खादितवती पानीपुरीं खादितवती रिसेप्शन् मम सुप्तवती इति भवेत् दोषेण स्वपितवती इति उक्तवती सुप्तवती ओके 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 निद्राक्रान्ता कक्षानन्तरं कणेहत्य सुप्तवती निद्राक्रान्ता अहं निद्राक्रान्ता अहं कणेहत्य कक्षानन्तरं कणेहत्य सुप्तवती आमां प्रति सोमवासरे तदेव भवति ओके अस्तु इदानीं सत्कृत्य इत्यत्र वदतु कणेहत्य इत्यत्र तु अस्माकं बहु किमपि वक्तुं शक्यते सत्कृत्य राजानं सत्कृत्य किं वद राजानं सत्कृत्य जनाः कार्याणि कुर्वन्ति राजानं सत्कृत्य जनाः कार्याणि कुर्वन्ति ओके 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 सम्यक् अस्ति समीचीनम् ओके असत्कृत्य इति वक्तुं शक्यते अनन्तरं अन्तर् अपरिग्रहे इत्यत्र जनाः राहुलम् असत्कृत्य कोलाहलं कृतवन्तः अस्तु ओके सम्यक् भगिनि समीचीनम् ओके अस्तु तर्हि अग्रे गच्छामः इतोपि चिन्तयितुं शक्नुवन्ति चेत् चिन्तयन्तु ओके देवी असुराणाम् अन्तर्हत्य गतवती इति कः देवी अथवा काली भगवती इति रणे असुरान् अन्तर्हत्य गतवती सम्यक् सम्यक् अस्ति
समीचीनम् अस्तु इत्येवं रीत्या वयं वाक्यानि कर्तुं शक्नुमः मम स्क्रीन् दृश्यते वा अथवा गतं वा न दृश्यते न दृश्यते वा न दृश्यते किमर्थम् अस्तु अधुना दृश्यते खलु इदानीं दृश्यते भगिनि अस्तु शुभदा भगिनी भवती एव पठतु पुरोव्ययम् इति आरभ्य पठतु अस्तु पुरोव्ययम् इति कृतवन्तः खलु पुरोव्ययम् इति सम्पूर्णतया कृतवन्तः वा आमां पुरस्कृत्य इति अस्माभिः चर्चितमासीत् ओके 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 तर्हि पुरस्कृत्य इत्यस्य उदाहरणं कोऽपि वक्तुमिच्छति वा पुरस्कृत्य तत् अस्ति देवी भागवते अस्ति ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ इति ब्रह्माणं पुरस्कृत्य गतवन्तः देवाः इति सम्यक् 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 समीचीनम् इत्युक्ते अत्र मया किञ्चित् योजितं तत्र आङ्ग्लभाषायाम् अर्थः अपि मया योजितः पुरस्कृत्य इत्युक्ते आनर् इत्यपि भवितुमर्हति अथवा पुरतः स्थापयित्वा इत्यपि भवितुमर्हति पुरस्कृत्य इति ओके इदानीम् अस्तं च इति पठतु भगिनि शुभदा भगिनि अस्तञ्च प्रथमे अध्याये चतुर्थे पादे अष्टषष्टितमं सूत्रम् अस्तञ्च अस्तम् इति मान्तम् अव्ययं क्रियायोगे गतिसंज्ञं स्यात् अस्तम् प्रथमान्तं च अव्ययं पुरोव्ययम् इत्यस्मात् अव्ययम् इत्यस्य अनुवृत्तिः उपसर्गाः क्रियायोगे इत्यस्मात् सूत्रात् क्रियायोगे इत्यस्य अनुवृत्तिः गतिश्च इत्यस्मात् सूत्रात् गतिः इत्यस्य अनुवृत्तिः प्राग्रीश्वरान्निपाताः इत्यस्य अधिकारः वर्तते इत्यतः गतिसंज्ञा निपातसंज्ञा च इत्यनयोः समुच्चयः भवति अनुवृत्तिसहितसूत्रम् अस्तञ्च अव्ययं क्रियायोगे गतिः निपाताः इति अस्ति अग्रे पठामि वा अथवा तावदेव वदामि न अग्रे पठतु भगिनि यथा अस्तं गत्वा अस्तं गत्य having set as in the sun moon having disappeared vanished भगिनि सूत्रस्य अर्थः एकवारम् उक्त्वा तदनन्तरम् उदाहरणं पठतु अस्तु अस्तु अस्तञ्च इति अस्तम् इति तत्र अव्ययमस्ति मकारम् अन्ते अस्ति इति कृत्वा मान्तम् अस्ति अव्ययमस्ति तस्य मान्तम् अव्ययं क्रियायोगे गतिसंज्ञं भवति इति अस्तञ्च इति सूत्रस्य अर्थः अत्र अस्तमिति प्रथमान्तमस्ति च इति अव्ययमिति अस्ति तत्र काश्चन अनुवृत्तयः भवन्ति पुरोव्ययम् इत्यस्मात् अव्ययम् इति अनुवृत्तिः उपसर्गाः क्रियायोगे इत्यतः क्रियायोगे इत्यस्य अनुवृत्तिः गतिश्च इत्यस्मात् गतिः इत्यस्य अनुवृत्तिः प्राग्रीश्वरान् निपाताः इत्यस्य तस्मात् अधिकारात् गतिसंज्ञा निपातसंज्ञा इत्यनयोः समुच्चयः नाम गतिसंज्ञा निपातसंज्ञा अपि भवति अत्र अनुवृत्तिसूत्रं भवति अस्तञ्च अव्ययं क्रियायोगे गतिः निपाताः इति तर्हि अत्र अस्माकं प्रवर्तमानः अत्र विषयः अस्ति गतिसंज्ञकम् इति तर्हि 1467 इति अस्ति पुरोव्ययं तत्रापि गतिसंज्ञं भवति इति सः एकः विषयः अत्र प्रवर्तमानः अस्ति इति कृत्वा अत्र अस्तञ्च इति चकारकरणेन तु तदेव सः एव विषयः अत्र अग्रे गच्छति इति एकः
अर्थः भवति तर्हि मान्तम् अस्तम् इति अव्ययस्य क्रियायोगे गतिसंज्ञं भवति इति सूत्रस्य अर्थः। यथा अस्तं गत्वा अस्तं गत्य इति, तर्हि आङ्ग्लभाषायाम् अत्र अर्थः दीयते having set as in sun, moon, having disappeared, vanished, having perished, ended. पुनरुदेति सूर्यः इत्यर्थः। अस्तं योगः गत्वा इत्यस्मिन् अस्तं इति अव्ययं गत्वा इति क्रियायोगे अस्तञ्च इति सूत्रेण गतिसंज्ञकं भवति। तादृशस्य गतिसंज्ञकस्य क्त्वा इति कृदन्तेन सह गतिसमासः कुगतिप्रादयः इत्यनेन सूत्रेण भवति। समासे नैपूर्वे क्त्वो ल्यप् इति सूत्रेण त्वा स्थाने ल्यबादेशः भवति। अस्तं योगः गम योगः ल्यप्, अस्तं योगः गम योगः य मकारस्य लोपः भवति। जलादि कित्ङित् प्रत्यये परे अनुदात्तोपदेशवनति तनोत्यादीनाम् अनुनासिकलोपो जलिङिति इति सूत्रेण अस्तं योगः ग योगः य ह्रस्वस्य पितिकृति तुक् इत्यनेन ह्रस्ववर्णस्य तुगागमः भवति। कृत् संज्ञके पित् प्रत्यये परे, अतः अस्तं योगः ग योगः तुक् योगः य अस्तं गत्य इति अस्त इति पदे मोनुस्वारः इत्यनेन पदान्ते मकारस्य स्थाने अनुस्वारः इति आदेशः भवति। अतः अस्तं इति अनुस्वारेण सहितं योगः गत्य वा पदान्तस्य इत्यनेन पदान्तस्य अनुस्वारस्य स्थाने परसवर्णादेशः भवति विकल्पेन। अस्तङ्गत्य, तत्र गत्य भवेत्, अस्तङ्गत्य इति एकं तु अनुनासिकवर्णेन सहितं, अन्यत् तु प्रथमं तु अनुनासिकवर्णेन सहितं, अन्यत् तु अनुस्वारेण सहितम् इति। तर्हि त्वान्तं कृदन्तं त्वातो सुनकसुनः इत्यनेन सूत्रेण अव्ययसंज्ञकं भवति। अतः तस्मात् त्वान्तात् सुबुत्पत्तिः यदा जायते तदा सुप्रत्ययस्य अव्ययादाप् सुपः इत्यनेन सुप्रत्ययस्य लुक् भवति। तर्हि अस्तङ्गत्य इति रूपं लभते। अत्रापि वा ल्यपि इति भवेत् सूत्रं, न तु अनुदातवनति तनोति, यथा य इति झलि नास्ति गतवर्गे भवति। आमां सत्यं सत्यं भगिनि, तत्र दोषः अस्ति। सत्यं। किन्तु यत्र मान्त अस्ति तत्र विकल्पेन व्यालपि इति अस्ति। किं किं वाल्यपि यदा ल्यप् परे अस्ति मकारान्त अन्ते अस्ति तत्र विकल्पेन भवति। यथा नकारान्त अन्ते अस्ति तत्र नित्यम् अस्ति यकारस्य गत्य गम्य इति वा? तथैव। केन सूत्रेण विकल्पेन भवति? वाल्यपि इति भवती एव उक्तवती। वाल्यपि इत्यनेन मकारस्य लोपः विकल्पेन भवति खलु? आमाम्। तर्हि मकारस्य लोपः विकल्पेन भवति चेत् एकस्मिन् पक्षे मकारः यथावत् तिष्ठति, परन्तु अत्र वाल्यपि इति कर्तुम् अत्र गम् धातुः न, अस्तम् इति शब्दे यः मकारः न, अस्तं न, गम् इति धातौ मकारस्य लोपः विकल्पेन भवति। अस्तु। गम् धातोः विकल्पेन लोपः भवति, अतः यत्र लोपः भवति तत्र गत्य इति भवति, अन्यस्मिन् पक्षे गम्य इति भवति। सत्यम् इति। आमाम्, ओके। तत्र अस्तु। तर्हि उदाहरणम् अत्र नीतमस्ति। अस्तम् इति अव्ययम् इति दत्तं, तर्हि अस्तम् इत्यस्य मान्तस्य अव्ययस्य क्रियायोगे गतिसंज्ञा भवति इति। तर्हि अत्र अस्तं गत्वा इति यत् अस्ति तत्र हैविंग सेट लाइक मून सन और मून डिसअपियर्ड वैनिश्ड पेरिश्ड एंडेड इति सर्वमस्ति। तर्हि पुनः उदेति सूर्यः इति अर्थः। अस्तङ्गत्य पुनरुदेति सूर्यः इत्यर्थः। अस्तु।
अस्तं योगः गत्वा, अत्र गत्वा इति अस्ति, अस्तम् इत्यस्य अव्ययं भवति इति उक्तं, तर्हि तस्य गम धातोः क्त्वान्त अव्ययस्य क्रियायोगे गति अस्तञ्च इति सूत्रेण गतिसंज्ञकं भवति। तत्र त्वा इत्यनेन गतिसंज्ञा कुगतिप्रादयः इत्यनेन गतिसमासः भवति। तर्हि तत्र त्वा इत्यस्य स्थाने समासे अनैपूर्वे क्वो ल्यप् इत्यनेन ल्यबादेशः। अस्तं योगः गम योगः ल्यप्, अत्र मकारस्य लोपः भवति, विकल्पेन भवति तत्र वा ल्यपि इत्यनेन। यत्र मकारस्य लोपः भवति तत्र अस्तं गम्य इति भवेत्, यत्र न भवति तत्र अस्तं गत्य इति भवेत्। तर्हि अस्तं यत्र मकारस्य लोपः न भवति तत्र मकारः तिष्ठति, तत्र तु अस्तं योगः गम योगः य अस्तं गम्य इति भवेत्। यत्र वाल्यपि इत्यनेन अन्यस्मिन् पक्षे मकारस्य लोपः भवति तत्र अस्तं योगः ग योगः य, तस्मात् अनन्तरं तुगागमः ह्रस्वस्य पिति कृति तुक् इत्यनेन। तर्हि अस्तं योगः ग तुक् य, तत्र अस्तं गत्य इति भवति। अस्तं इति पदमस्ति, अतः अव्ययम् इति पदमस्ति इति कृत्वा तत्र मोनुस्वारः इत्यनेन मकारस्य स्थाने अनुस्वारः, अपि च वा पदान्तस्य इत्यनेन विकल्पेन परसवर्णादेशः अपि भवति। अतः अस्तङ्गत्य अनुनासिकस्वरेण सहितम् अनुस्वारेण सहितम् इति रूपद्वयम् अत्र भवति। आहत्य अपि च क्त्वान्तं कृदन्तम् अस्ति, अतः त्वातो सुन्कसुनः इत्यनेन अव्ययसंज्ञकमपि भवति। अतः तस्य सुबुत्पत्ति भवति, परन्तु अव्ययादाप्सुपः इत्यनेन सुब्लुक् अपि भवति। तर्हि अस्तङ्गम्य अस्तङ्गत्य इति रूपत्रयम् अत्र भवन्ति इति समीचीनं वा भगिनि? रूपचतुष्टयं न भवति वा? हा, चतुष्टयं, हा क्षम्यतां, रूपचतुष्टयं भवति। आमाम्। अस्तङ्गम्य इत्यत्रापि अनुनासिकस्वरेण सहितम् अनुस्वारेण सहितम् इति, तत्र रूपद्वयं, गत्य अत्रापि रूपद्वयम् इति रूपचतुष्टयं भवति। सत्यं। सम्यक्। अत्र वाक्यद्वयमस्ति, पठामि वा? सः एव तदपि पठतु। आमाम्। अस्तम् इति शब्दः यदि अव्ययं नास्ति तर्हि गतिसंज्ञा अपि न भवति, गतिसमासः अपि न भवति, समासाभावे ल्यबादेशः अपि न भवति, तुगागमः अपि न भवति। अतः अस्तं गत्वा इति भवति। अत्र अस्तम् इति द्वितीया एकवचनान्तं रूपं भवति। अस्तु, अस्त इति अस्तम् इति तु अव्ययम् अस्ति, परन्तु अव्ययस्य द्वितीय एकवचनान्तरूपम् इत्युक्ते तत्र गत्वा इत्यस्य कर्मरूपेण प्रयुक्तम् इति अर्थः तावदेव। परन्तु अत्र अव्ययं नास्ति तर्हि किं भवति इति? ओके, अत्र तु अव्ययं, सत्यं, यदि अव्ययं नास्ति चेत् तर्हि तत्र अस्तम् इति कश्चन तत्र किञ्चित् कश्चन शब्दः अस्ति खलु, अस्तम् इति शब्दः, अतः द्वितीया इति उक्तं। सत्यम्, अतः द्वितीया इति उक्तं। तर्हि सूर्यास्तम् अभवत् इति वदामः। इदानीम् अस्तशब्दस्य लिङ्गम् एकवारं पश्यामि। तर्हि अस्तम् इति तु अव्ययम् अस्ति, अव्ययं विना तस्य शब्दः अस्तः इति शब्दः वा? तर्हि पश्चिमपर्वतः इति दृश्यते अमरकोशे। अस्त पुल्लिङ्गे, अस्तः इति पुल्लिङ्गे अस्ति भगिनि शब्दः। अस्तः इति पुल्लिङ्गे शब्दः। अस्तम् इति शब्दः यदि अव्ययं नास्ति चेत् गतिसंज्ञा नास्ति इति उक्तं, तर्हि सः शब्दः अस्तः इति शब्दः, तस्य द्वितीया विभक्ति अन्तरूपम् अस्तम्। आम्,
तर्हि अस्त इति पुल्लिङ्गे अस्ति चेत् पश्चिमपर्वतः इति अमरकोशे अर्थः दत्तः अस्ति। न न न पश्चिमपर्वतः इति न, पश्चिमपर्वतः इति अन्य कश्चन अर्थः भवितुम् अर्हति। अस्तः इति शब्दः अस्तम् इत्यस्मिन् अर्थे एव अस्ति, हेविङ्ग् सेट्, सेटिङ्ग् इति अर्थः, सेट् इति अर्थः। अस्तु। किन्तु यदि क्रियायोगे यथा इदानीं वयं दृष्टवन्तः सूत्रे अस्तं च, तो इत्यस्य अर्थः भवति यदा सूर्य गच्छति तदनन्तरं पुनरागच्छति इति अर्थं भवति। पुनः वदतु। सूर्यास्त जातः तदनन्तरं पुनः सूर्य उदयः भवति इति अर्थमस्ति अस्तं च इत्यस्य। पुनः उदेति न, अस्तं गत्य पुनः उदेति इति वाक्यं, तत्र वाक्यं भिन्नम् अस्ति। अस्तं गत्य पुनः सूर्यः उदेति, हेविङ्ग् सेट् इट् रैसस् अगेन् इति वाक्यं तत्र। अस्तं गत्य इत्युक्ते पुनः उदेति इति अर्थः नास्ति तत्र। अस्तं गत्य इत्युक्ते अत्र अहं किं करोमि इति चेत् किञ्चित् परिष्करोमि, तत्र किञ्चित् भ्रमात्मकम् अस्ति इति भाति। तत्र विवक्षा का इति चेत् वाक्यमस्ति अस्तं गत्य पुनः सूर्यः उदेति इति वदामि चेत् सम्यक् भवति। अस्तं गत्य पुनः सूर्यः उदेति, पुनः उदेति सूर्यः इति वाक्यं। परन्तु अस्तं गत्य इत्यस्य अर्थः अस्ति हेविङ्ग् सेट्, हेविङ्ग् सेट् इट्स् डूयिङ्ग् सम्थिङ्ग्, हेविङ्ग् सेट्। समान अर्थः यथा पुल्लिङ्ग पदमस्ति अस्तः। आमामामाम्, धन्यवादः। अन्यत् अस्ति क्त प्रत्ययान्त इति अत्र शब्दार्थकौस्तुभे दत्तमस्ति। अस्यन्ते रविकिरणाः अत्र इत्यर्थे। अत्र असुक्षेपणे क्त प्रत्ययः इति अस्त। किम् असुक्षेपणे इत्यर्थे अस्ति वा? आमाम्, असुक्षेपणे योगः क्त प्रत्ययः अस्त इति। अस्यन्ते रविकिरणाः यत्र इति इति तत्र एते अस्तः इति सप्रत्ययान्तशब्दः अपि भवितुमर्हति। अथवा अथवा तत्र अस्तः इति यः पुल्लिङ्गः शब्दः सः सप्रत्ययान्तः एव भवेत् वा, नो चेत् अस्तः इति अन्यः अपि शब्दः अस्ति वा इति द्रष्टव्यम्। अपि च अस्तः इति असुक्षेपणे क्त प्रत्ययान्त भवति चेत् सूर्यः अस्तः इति अपि वक्तुं शक्यते इति मन्ये। गत्यर्थकः अस्ति इति कृत्वा क्त प्रत्ययान्तः खलु। सूर्यः अस्तः इत्युक्ते तत्र कर्त्रार्थे अस्तः गत्यर्थकः, कर्त्रार्थे इति वदति वा? अस्तः इति तत्र अस्ततोः अर्थः कः? गमनम् इति अर्थः अस्ति वा? क्षेपणे, असुक्षेपणे इति अस्ति। क्षेपणे इति तु गमनम् इति अर्थः नास्ति खलु। असुक्षेपणे, क्षेपणे गमनं भवति न? क्षेपणे, असुक्षेपणे इति धातुः सकर्मकः धातुः। क्षेपणे मीन्स् टु थ्रो। थ्रो इति क्रिया गमन न इत्युक्ते सर्वे धातवः क्रियावाचकाः, अतः सर्वे गत्यर्थकाः इति न। अस्तु, सर्वेषु धातुषु क्रिया अस्ति इति कृत्वा गतिः अस्ति इति न। किन्तु व्यवहारे वयं वदामः सूर्यास्तः कदा अस्ति इति वयं वदामः न व्यवहारे। सूर्यास्तः इति वयं वदामः। सूर्यः अस्तं गतः इति वदामः खलु। सूर्यः अस्तः इति वदामः वा? सूर्यास्त समय काल किम् अस्ति, सूर्य उदय काल किम्? सूर्यास्तः इति वयं वदामः। सूर्यास्तः इति वयं वदामः चेत् सूर्यास्तः इति समस्तपदस्य विग्रहवाक्यं किम्? सूर्यस्य अस्तः। किं? सूर्यस्य अस्तः इति षष्ठी तत्पुरुष? न, सूर्यस्य अस्तः इति न, सूर्यस्य अस्तः इति न। सूर्यास्तः इति वयं वदामः चेत् सूर्यास्तः इत्यस्य
सूर्यस्य अस्तं सूर्यास्तं सूर्यस्य अस्तं सूर्यास्तं तत्र अस्तम् इति शब्दः अव्ययं सूर्यस्य अस्तं सूर्यास्तम् अस्तु यदि सूर्यस्य अस्तः इति वयं वदामः चेत् सूर्यस्य अस्तः इति वाक्यं सम्यक् अस्ति वा न कारणं कि तान्तपदेन षष्ठी तत्पुरुषसमास निषिद्धमस्ति न तान्तपदेन तु तत्र षष्ठी एव न लभ्यते खलु आम् सूर्यः इति कर्ता अस्ति वा कर्म अस्ति वा किम् अस्ति कर्ता भवति न सूर्यास्त अस् धातुः अस्यति अस् धातुः लट्लकारे अस्यति सूर्यः अस्यति इति अस्माकं वाक्यं तत्र सूर्यः कर्ता खलु तर्हि सूर्येण अस्तम् इति भवति तत्र भावे प्रयोगे सूर्येण अस्तम् खलु आम् सूर्येण अस्तं तर्हि सूर्यशब्दस्य षष्ठीविभक्तिः कथं जायते षष्ठी सूर्यः अनुक्तः अस्ति इति कृत्वा सूर्यस्य अस्तम् इति वाक्यं भवितुमर्हति सूर्यस्य अस्तम् तर्हि तत्र सूर्यस्य अस्तम् इति वदामः तत्र समासस्य प्रसङ्गः कथम् अव्ययरूपेण स्वीकृतं चेत् समासं भवितुमर्हति सूर्यास्तम् इति परन्तु अनुक्तकर्ता इति कर्तृकर्मणोः कृति इत्यनेन स्वीकृतं चेत् तत्र समासः न भवति न लोकाव्यय इत्यनेन समासः तत्र षष्ठी एव न भवति न लोकाव्यय निष्ठाकलर्तॄणाम् इत्यनेन तत्र षष्ठीविभक्तिः न जायते खलु अतः सूर्यास्तः इति वयं वदामः चेत् सूर्यास्तम् इति शब्दकल्पद्रुमे सूर्यास्तम् इति दत्तं तत्र अपुंसुत्लीबे एव दत्तमस्ति भगिनी नमस्ते एवं भवितुमर्हति वा बहुव्रीहि कालशब्दस्य विशेषणं खलु सूर्यस्य अथवा सूर्येण अस्तु किमपि भवतु यस्य सः इति कालशब्दस्य विशेषणमिति स्वीकुर्मः चेत् बहुव्रीह्यः भवितुमर्हति विग्रहवाक्यं वदतु कृपया विग्रहवाक्यं सूर्यस्य तत्र डिबेटबल् अस्ति सूर्येण अस्तं यस्य सः इति अथवा सूर्यस्य अस्तं यस्य सः इति कालशब्दस्य विशेषणं यस्य सः सूर्येण अस्तं यस्य सः सूर्यास्तः कालः सूर्यास्तः कालः इति किञ्चित् चिन्तनीयं महोदय तादृशसमासः भवति वा इति चिन्तनीयं किञ्चित् अतः चिन्तयामः तत्र गृहपाठरूपेण चिन्तयामः सूर्यास्तः इत्यत्र नपुंसकलिङ्गे तु सम्यक् अस्ति पुल्लिङ्गे कथं भवति सूर्यास्तः इति कथं भवति इति चिन्तयामः किञ्चित् अस्तः इति शब्दः तत्र अव्ययं नास्ति पुल्लिङ्गे अस्ति तप्रत्ययान्तशब्दः अस्ति वा इति किञ्चित् तत्र द्रष्टव्यं तत्र अस् धातोः तप्रत्ययः अस्तः इति एव अस्ति अस्तः अस्तास्तम् अत्र सूर्येण अस्तः इति एव भवति खलु सूर्येण अस्तः इति कर्तृकर्म किम् अस्ति तत्र तृतीया तत्पुरुषसमासः कर्तृकरणे कृता बहुलं सूर्येण अस्तं रामेण हतं तत्र बहुव्रीह्यः उक्तं चेत् तादृशनियमस्य चिन्तनमपि न करणीयं खलु कीदृशनियमः सूर्यस्य अस्तं यस्य सः कालः इति सूर्यास्तः कालः इति तत्र सूर्यस्य अस्तम् इति विभजनप्रयोगः एव तत्र समासः अपि अनिष्टः खलु किमर्थम् इति चेत् अस्तशब्दः सप्रत्ययान्तशब्दः अस्ति चेत् विशेषणम् अस्ति चेत् तर्हि पुनः बहुव्रीहिसमासस्य आवश्यकता नास्ति विशेषणं कर्तुं बहुव्रीहिसमासः क्रियते अत्र पूर्वमेव विशेषणम् अस्ति चेत् तदानीं बहुव्रीहिसमासस्य आवश्यकता नास्ति अपि च सप्रत्ययान्तशब्दः बहुव्रीहिसमासे पूर्वम् एव प्रायेण भवति
निष्ठाप्रत्ययान्तशब्दस्य प्रयोगः पूर्वं भवति बहुव्रीहिसमासे। अतः विरलतया एव उत्तरपदे भवति। उत्तरपदे तत्र विशेषणमेव अस्ति चेत् पुनः किमर्थं बहुव्रीहिसमासः? अस्तः इति शब्दः विशेषणमस्ति। तत् अस्तम् इति पदम् अव्ययं खलु, तत्र अस्तः इति रूपं न दृश्यते खलु। अस्तः इति रूपं दृश्यते। अस्तः इति तु असुक्षेपणे इति धातोः तप्रत्ययान्तरूपम् अस्तः, अस्ता, अस्तम् इति अस्ति। क्षेपणे इत्युक्ते टुत्रो, अत्र सूर्यस्य त्रो अपि च तत्र कः असुक्षेपणे इति धातुः अत्र प्रयुज्यते वा इति तत्र किमस्ति? शुभदा भगिनी भवती किमपि उक्तवती कोशात् असुक्षेपणे इति? हा, सुक्षेपणे अस्यन्ते रविकिरणाः यत्र इति तस्य विग्रहः दीयते अत्र शब्दार्थकौस्तुभे। रविकिरणाः इत्युक्ते तत्र सूर्यस्य लैट् यत्र पतति इति अर्थः खलु। सूर्यकिरणाः यत्र पतन्ति इति अर्थः खलु तत्र, न वा? आम्, न तु सूर्यास्तः इति अर्थः नास्ति खलु तत्र। अस्यन्ते इत्युक्ते यत्र पतन्ति सूर्यकिरणाः इति अर्थः इति अहं चिन्तयामि तत्र, न तु सूर्यास्तम् इति। अस्तु, तस्य विषये चिन्तनं कुर्मः गृहपाठरूपेण किञ्चित्। तर्हि अस्तः इति शब्दस्य प्रयोगः कथं भवति इति चिन्तयामः। इदानीम् अग्रे गच्छामः वा? अत्र सूत्रार्थे को संशयः अस्ति वा? अस्तञ्च इति सूत्रं, तत्रापि क्रियायोगे कति संज्ञा भवति अस्तम् इति अव्ययस्य? धातु योगेन भवति केवलं, यथा अस्तं च इति अव्ययं क्रियायोगे, क्रिया कृ भू अस् धातु योगे एव भवेत्। न, अत्र तु अत्र गम् धातोः विषये एव उक्तं भगिनि, अन्य धातोः विषये न दृश्यते। अस्तु, सामान्यतया कृभु अस्ति इति वदामः। तु इदानीं यत् नूतन वयं पठामः सूत्राणि नूतनानि, तेषाम् इति नियमना अस्ति तु कृ अस् भू धातु योगे इति समासः भवेत्, यथा कुगति प्रादे इति समासेन इति सूत्रेण वयम् उक्तवन्तः कृ भू अस् अनेन योगे भवति। सामान्यतया अस्ति, परन्तु अत्र अपवादः अपि सन्ति खलु, यत्र मनोहत्य आमां घात इति तादृशसूत्रेषु एतादृश उदाहरणमेव लभ्यते। अतः अत्र अस्तं भूय इति प्रयोगः न दृश्यते। अस्तं भूय अथवा अस्तं कृत्य इति नास्ति। अस्तु, धन्यवादः भगिनि। अस्तु, तर्हि इदानीम् अग्रे गच्छामः। धन्यवादः भगिनी, क्षम्यतां। तत्र अस्तं गम्या इति शब्दः अस्ति वा? यतोहि तत्र काशिकायमपि न दत्तम्, उदाहरणम् अस्तं गत्य एव दत्तं भगिनि, गम्या इति भवति वा? परन्तु सूत्रेण तु भवति एव, काशिकायां सर्वाणि रूपाणि न दीयन्ते। एवं वा? अस्तु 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 भगिनि। काशिकायां सर्वाणि रूपाणि सर्वत्र न दीयन्ते। इवन् अन्यत्रापि पूर्वमपि एव आसीत्, सर्वाणि रूपाणि न प्रदर्श्यन्ते। परन्तु सिद्धान्तकौमुद्यामपि न दत्तं, तत्रापि न दत्तं, परन्तु सूत्रे तु सिद्ध्यति इति तु अवगम्यते, परन्तु तत्र न दत्तम् इत्येव। यतोहि तत्र काशिकायां सर्वदा दास्यन्ति, यानि उदाहरणानि भवन्ति, रूपाणि भवन्ति, सर्वाणि दास्यन्ति प्रायः। तत्र सर्वदा इति न, सर्वदा न। एवं वा? अस्तु। अत्र पदमञ्जर्याम् अस्माकं प्रश्नस्य उत्तरं तत्र अस्ति। अस्तं कृत्वा इति असुक्षेपणे निष्ठा इति तत्र ननु लाक्षणिकत्वात् एव अत्र न भवति इति तत्र
सः इति शब्देन न भवति इति अत्र उक्तमस्ति तदनन्तरं पठिष्यामः काशिकायां पश्यामः चेत् अस्य असुक्षेपनिष्ठा पूर्वदिक्प्रतिषेधे चकारः अव्ययम् ओके तत्र पश्यामः असुक्षेपणे इत्यस्य विषये दत्तमस्ति अत्र तु चत्वारि रूपाणि तु सन्ति एव अत्र संशयः नास्ति आम् अस्तमिति पदम् अस्ति अतः वापदन्तस्य इति तु भवति एव ओके तर्हि अग्रे गच्छामः तर्हि इदानीं किं सरला भगिनी अग्रे पठति वा अच्छगत्यर्थपदेषु आं भगिनि अच्छगत्यर्थवदेषु इति प्रथमाध्यायस्य चतुर्थपादे नवषष्ठीसूत्र अच्छ इति अव्ययम् अभिशब्दस्य सम्मुख नवषष्टितमं सूत्रम् नवषष्टितमं सूत्रं धन्यवादः अच्छ इति अव्ययम् अभिशब्दस्य सम्मुखः अर्थे वर्तते सः शब्दः गत्यर्थेषु धातुषु वदतौ च गतिसंज्ञौ भवति अर्थात् गत्यर्थकधातोः तथा वद इति धातोः योगे अच्छ इति अव्ययं गत्यसंज्ञकः भवति गतिः अर्थः येषां ते गत्यर्थाः बहुव्रीहि गत्यर्थाश्च वदश्च तेषाम् इतरेतरयोगद्वन्द्व गत्यर्था वदाः तेषु गत्यर्थवदेषु अच्छ अव्ययं गत्यर्थवदेषु सप्तम्यन्तं पुरो अव्ययम् इत्यस्मात् अव्ययम् इत्यस्य अनुवृत्ति उपसर्गा क्रियायोगे इत्यस्मात् सूत्रात् क्रियायोगे इत्यस्य अनुवृत्ति गतिश्च इत्यस्मात् सूत्रात् गति इत्यस्य अनुवृत्ति प्रागीश्वरा निपाताः इत्यस्य अधिकारः वर्तते इत्यस्य गतिसंज्ञा निपातसंज्ञा च इत्यनयोः समुच्चयः भवति अनुवृत्तिसहितसूत्रम् अच्छ अव्ययं गत्यर्थवदेषु क्रियायोगे गतिः निपाताः अच्छ इति अव्ययम् अस्ति तस् अभिशब्दस्य सम्मुख इत्यस्य अर्थः भवति तो अच्छ इति मीन्स् सम्मुख इति अर्थमस्ति कदा इति अर्थम् आगच्छति यदा गत्यर्थस्य धातु गत्यर्थकधातुषु वा वद धातु इति यद् योगे अस्ति तदानीम् अच्छ शब्दस्य अव्ययं सम्मुख अर्थ इति भवति इति अस्ति वद इति अपि केवलं वद धातु एव भवेत् न तु यथा गत्यर्थक बहवः धातवः सन्ति इति नास्ति न वद धातु अत्र गत्यर्थकधातवः वद धातुः अतः एव तत्र उक्तमस्ति सः शब्दः गत्यर्थेषु धातुषु वदतौ च गतिसंज्ञः भवति अस्तु अच्छ इति अव्ययम् अस्ति गत्यर्थ वद धातु येषां सह गत्यर्थ वद तेषाम् इतरेतरयोग दन्द अस्ति गत्यर्थवदेषु इति बहुव्रीहि येषां सह गत्यर्थकः वा वद धातु अस्ति इति बहुव्रीहि भवति अपि उपसर्ग क्रियायोगे इत्यस्य अनुवृत्ति कारणके क्रियायोगं वद अथवा गत्यर्थक धातोः योगे भवति गति इति संज्ञा अपि भवति गतिसंज्ञा प्रागीश्वरनिपातस्य अधिकारः अस्ति तो अनुवृत्तिसहितसूत्रमस्ति अच्छ अव्ययं गत्यर्थवदेषु क्रियायोगे गतिः निपातः सो अच्छ इति अव्ययम् अस्ति गत्यर्थवदेषु इति अस्ति गत्यर्थकधातवः अपि वद् धातुः तेषाम् इतरेतरद्वन्द्व तेषु क्रियायोगे इति सप्तमी विभक्ति क्रियाविषये सप्तमी अस्ति गतिः इति संज्ञा अस्ति निपातः अपि तस्य अधिकारः अस्ति निपातसंज्ञा अपि अस्ति तो इति अव्ययं गति निपातसंज्ञा त्रयं संज्ञा अत्र अपि अस्ति अस्मिन् सूत्रे बहु समीचीनं भगिनि अच्छा इति अस्य सम्मुख इति मन्तव्यम्
समीचीनं समीचीनं धन्यवादः। सम्यक् भगिनि। तर्हि अग्रे अन्य कोऽपि पठतु भगिनि, समयः अतीतः। तर्हि धन्यवादः। तर्हि वंशी भगिनी अग्रे पठति वा गत्यर्थकधातुः इति? आम् आं भगिनि। गत्यर्थधातुः अच्छ गत्वा इति उदाहरणमस्ति। अच्छ गत्या अभिमुखं गत्वा इत्यर्थः। having approached, having gone towards, having reached. कस्यचित् समीपम् अथवा सम्मुखं गत्वा, going towards or approaching इत्यर्थः। अच्छ योगः गम् योगः त्वा इत्यस्मिन् अच्छ इति अव्ययस्य गत्वा इति क्रियायोगे अच्छगत्यर्थवदेषु इति सूत्रेण गतिसंज्ञकं भवति। तादृशस्य गतिसंज्ञकस्य त्वा इति कृदन्तेन सह गतिसमासः कुप्रतिप्रादयः इत्यनेन सूत्रेण भवति। समासे नै पूर्वे त्वो ल्यप् इति सूत्रेण त्वा स्थाने ल्यबादेशः भवति। अच्छ गम् अच्छा योगः गम् योगः ल्यप् अच्छ गम् अच्छा योगः गम् योगः य मकारस्य लोपः भवति। जलादिकित् प्रत्यये परे तत्रापि वाल्यपि इत्यनेन सूत्रेण तत्र गम् इत्यस्य मकारस्य लोपः भवति। ह्रस्वस्य पिति कृति तुक् इत्यनेन ह्रस्ववर्णस्य तुगागमः भवति। कृत्संज्ञके पित् प्रत्यये परे अच्छा योगः गम् योगः तुक् योगः य अच्छगत्य अच्छा योगः गत्य इति भवति। त्वान्तं कृदन्तं त्वातोसुङ्कसुनकः सुनः त्वातोसुङ्कसुनः इति सूत्रेण अव्ययसंज्ञकं भवति। अतः तस्मात् त्वान्तात् सुपुत्पत्तिः यदा जायते तदा सुप्रत्ययस्य अव्ययात् आप्सुपः इत्यनेन सुप्रत्ययस्य लुप् भवति। तर्हि अच्छगत्य इति रूपं लभते। अत्रापि रूपद्वयं भवति इति अच्छगत्य अच्छगम्य इति भवति प्रायः चिन्तयामि भगिनि। किमर्थं रूपद्वयं? तत्रापि वाल्यपि इत्यनेन सूत्रं प्रवर्तते किल, तत्र गम् आमामां गम् धातुः अस्ति इति कृत्वा वदति खलु, मकारान्त धातुः। अस्तु, तत्र उदाहरणमस्ति अच्छगत्या गत्वा इति अच्छगत्या इति उदाहरणमस्ति। तत् कथं प्राप्तम् इत्युक्ते अच्छायोगः गत्वा इति पृथक् किं वदामि समासस्य विग्रहवाक्यमस्ति। अच्छगत्वा इति विग्रहवाक्यमस्ति। अच्छगत्या इति अर्थः किमस्ति, कः अस्ति इत्युक्ते अभिमुखं गत्वा इति अर्थे हेविङ्ग् अप्रोच् हेविङ्ग् गान् टुवर्ड्स् हेविङ्ग् रीच्। अच्छा इति अभिमुख अर्थे अस्ति इति कारणात् तत्र तस्य अर्थः लभ्यते। कस्यचित् समीपम् अथवा सम्मुखं गत्वा, तत्र गोयिङ्ग् टुवर्ड्स् अप्रोचिङ्ग् इति अर्थे अस्ति। स्वरूपसिद्धिः कथं भवति इत्युक्ते अच्छायोगम् इति क्रियापदमस्ति। त्वान्तं कृदन्तेन सह यदि गतिसमासः भवति तत् त्वा इति योजयामः, तत्र तु गतिसमासः भवति। प्रथमं तु त्वातोसुङ्कसुनः इत्यनेन तत्र अव्ययसंज्ञा भवति, कृदन्तेन तत्र अव्ययसंज्ञा भवति। तस्मात् अच्छगत्यर्थवदेषु इति सूत्रेण तत्र गतिसमासः भवति। तत्र क्षम्यतां, समासात् अनन्तरं तत्र त्वातोसुङ्कसुनः इत्यनेन तत्र त्वान्तम् अव्ययसंज्ञं भवति। तस्मात् कुप्रतिप्रादयः इति सूत्रेण तत्र क्रियायोगे अव्ययस्य तत्र समासः भवति। समासे नै पूर्वे चो ल्यप् इति सूत्रेण त्वा इत्यस्य ल्यप् आदेशः भवति। अनुबन्धलोपानन्तरं या अवशिष्यते गम् इति मकारान्तधातुः अस्ति इति कारणात् वाल्यपि इति सूत्रेण मकारस्य लोपः भवति विकल्पेन। अतः एकस्मिन् पक्षे गम् भवति, एकस्मिन् पक्षे गा अवशिष्यते। अच्छा योगः गा योगः य इत्यस्मिन् तत्र ह्रस्ववर्णः अस्ति गकारः इति कारणात् तुगागमः भवति। अच्छ तुक्कागमेन तत्र अच्छगत्या इति रूपं भवति। अन्यस्मिन् पक्षे यत्र तुगा मकारस्य लोपः न भवति तस्मिन् पक्षे अच्छगम्य इत्येव भवति, यतोहि तत्र तुगागमः न भवति। अतः रूपद्वयं भवति, अच्छगम्य अपि च अच्छगत्या इति चिन्तयामि भगिनि। आमामां समीचीनम्। आमाम्, अत्र गम्यः अस्तमिति नास्ति तत्र, अतः रूपद्वयमेव।
रूपद्वयम् सत्यम्। ओके समीचीनमस्ति भगिनि सम्यक् अस्ति प्रक्रिया तु समाना एव। छेदने इति धातुः इति दृष्टवती कुत्र अत्र अच्छ इत्यत्र छेदने इति धातुः अच्छ इत्यत्र तु न क्षति दृष्टिं सम्मुखत्वात् आभिमुख्ये इति वाचस्पत्यामस्ति न क्षति दृष्टिं सम्मुखत्वात् इति तस्य अर्थः अच्छ इति शब्दस्य वदति वा? आमाम् अच्छ इति क्षति इति कृतमत्र श्रूयते मध्ये पुनः वदतु। छो छेदने इति धातुः तत्र स्वीकृतं तस्मात् क प्रत्ययः इति दत्तमस्ति न क्षति दृष्टिम् इति तत् आभिमुख्ये सम्मुखत्वात् इति तर्हि समीचीनं सम्यक् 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 अस्तु अत्र परिष्कृतं मया तत्र ओके वाल्यपि इति भवति अत्र ओके ओके अन्यत् उदाहरणम् इदानीं वद् धातोः योगे विजयलक्ष्मी भगिनी वदति वा वद् धातोः स्क्रीन् न दृश्यते वा? अहं तु मम सङ्गणके न दृश्यते भगिनि अद्य कनेक्षन् क्लेशः अस्ति भगिनि न जाने अस्माकं करपत्रे पठामः भगिनि चिन्ता मास्तु। अत्र क्लेशः अस्ति अद्य कनेक्षन् मध्ये प्राब्लम् मया सङ्घर्षः क्रियते बहुवारम् अस्तु इदानीं दृश्यते वा वद् धातुः दृश्यते कृपया भगिनि विजयलक्ष्मी भगिनी वद् धातुः अच्छ उद्य तत्र सन्धि भवति अच्छोद्य अभिमुखम् उक्त्वा इत्यर्थः अभिमुखं गत्वा कथनं स्पीकिङ्ग् आफ्टर् अप्रोचिङ्ग् इत्यर्थः अच्छ योगः वद् योगः क्त्वा इत्यस्मिन् अच्छ इति अव्ययस्य उदित्वा इति क्रियायोगे अच्छ गत्यर्थवदेषु इति सूत्रेण गतिसम्यकं भवति। तादृशस्य गतिसम्यकस्य क्त्वा इति कृदन्तेन सह गतिसमासः कुगतिप्रादयः इत्यनेन सूत्रेण भवति। समासे नै पूर्वे क्त्वो ल्यप् इति सूत्रेण त्वा स्थाने ल्यप् आदेशः भवति। अच्छ योगः वद् योगः ल्यप् अच्छ वद् योगः य वचि स्वपि यजादीनां किति इत्यनेन वच् स्वप् यज् वप् वः वस् वद् वे ह्वे श्वी व्ये इत्येषां धातूनां सम्प्रसारणं भवति किति प्रत्यये परे। अतः अच्छ योगः वद् इत्यस्य अच्छ योगः उद् योगः य अच्छ योगः उद्य अनन्तरं गुणसन्धि कृत्वा अच्छोद्य इति भवति। त्वान्तं कृदन्तु त्वातोसुन् कसुनः इत्यनेन सूत्रेण अव्ययसम्यकं भवति। अतः तस्मात् त्वान्तात् सुबुत्पत्तिः यदा जायते तदा सुप्रत्ययस्य अव्ययात् आप्सुपः इत्यनेन लुप् भवति। तर्हि अच्छोद्य इति रूपं लभते। अत्र वद् धातोः अच्छ इति अव्ययमस्ति अभिमुखम् इति अर्थे। अच्छ वद् धातोः वचि स्वपि यजादीनां किति इति सूत्रेण तत्र वद् धातु अपि अस्ति सम्प्रसारणं भवति। अतः वद् इत्यस्य स्थाने उद् इति भवति। वकारस्य स्थाने उकारः आयाति सो उद् इति भवति। अतः
किं प्रक्रिया कथमस्ति इति अच्छ योगः वद् योगः त्वा अभिमुखम् इत्यस्य गतिसंज्ञा अस्ति अतः अच्छ योगः वद् योगः त्वा इति अत्र किम् अस्ति भगिनि त्वा इति प्रत्ययः अच्छ इति अव्ययस्य वद् योगः त्वा इति योगे वद् योगः त्वा उदित्वा इति रूपं भवति सम्प्रसारणात् अपि च अच्छ योगः गत्यर्थवदेषु इति सूत्रे तत्तु अभवत् अच्छ इत्यस्य गतिसंज्ञा अस्ति अच्छ गत्यर्थवदेषु योगे अच्छ इत्यस्य गतिसंज्ञा भवति अत्र निमित्तम् अच्छ इत्यस्य वद् धातोः योगे अच्छ इत्यस्य गतिसंज्ञा अभवत् इदानीं कुगतिप्रादयः इति सूत्रेण गतिसंज्ञकस्य त्वा इति कृदन्तेन सह समासः भवति अतः अच्छ योगः वद् योगः त्वा इति तत्र त्वा इत्यस्य गतिसंज्ञा अस्ति खलु अतः तत्र समासे नै पूर्वे त्वो ल्यप् इत्यनेन त्वा इत्यस्य ल्यबादेशः भवति अतः अच्छ योगः वद् योगः ल्यप् इति भवति अत्र ल्यप् इत्यस्य अनुबन्धानां लोपानन्तरं य इति अवशिष्यते अच्छ योगः वद् योगः य अपि च वचिस्वपि यजादीनां किति इत्यत्र वद् इति धातु अस्ति इति कृत्वा वद् इत्यस्य सम्प्रसारणं भवति किति प्रत्ययपरे अतः वद् इत्यस्य इदानीं रूपम् उद् इति भवति अच्छ योगः उद् योगः य उद् योगः य उद्य इति केवलं वर्णमेलनम् अच्छ योगः उद्य इत्यत्र गुणसन्धिः भवति अकारस्य उकारेण सह तत्र किं भवति अच्छोद्य इति रूपं सिद्ध्यति इदानीं त्वान्तम् इति त्वात्वसुन् कसुनः इति सूत्रेण अव्ययसम्यकं भवति अतः अच्छोद्य इत्यपि सम्यकं भवति अतः तत्र सुबुत्पत्ति यदा जायते अव्ययात् आप् सुपः इत्यनेन सुपः लोपः भवति अच्छोद्य इति अव्ययरूपं लभ्यते अग्रे पठामि वा भगिनि बहु समीचीनं भगिनि धन्यवादः सम्यक् अस्ति अत्र प्रक्रिया अवगम्यते खलु क्लेशः नास्ति इति मन्ये तर्हि अग्रे गच्छामः तर्हि न श्रूयते वा अग्रे पठ्यते अच्छ इति अव्ययस्य न एकक्षणं भगिनि क्षमे धन्यवादः भगिनि धन्यवादः भगिनि अभिमुखं स्वच्छं निर्मलः हरि ओम् इन्द्रियं इति अभिमुखम् इति अर्थः तु इदानीमेव दृष्टवन्तः भगिनी सम्यक् भगिनी विजयलक्ष्मी भगिनी अपि च निर्मलः इति अपि अर्थः अस्ति इन्द्रियम् अपि च भल्लुकः यदा अस्य अर्थः निर्मलः स्वच्छः वा भवति तदा अयं विशेषणम् अस्ति विशेषणत्वात् अस्य रूपाणि त्रिषु लिङ्गेषु भवन्ति निर्मलः इत्यस्मिन् अर्थः अच्छ इति शब्दः अव्ययं नास्ति अच्छ इति शब्दः यदि अव्ययं नास्ति तर्हि गतिसंज्ञा अपि न भवति गतिसमासः अपि न भवति समासाभावे ल्यवादेशः अपि न भवति अतः जलम् अच्छं गच्छति जलं निर्मलं गच्छति इत्यर्थे जलम् अच्छं गच्छति तत्र निर्मलः स्वच्छः इति विशेषणम् अस्ति इति कृत्वा त्रिषु लिङ्गेषु रूपाणि भवन्ति अतः निर्मलः इत्यस्मिन् योगे अच्छ इति शब्दस्य किं
गतिसंज्ञा अपि न भवति, अतः तत्र गतिसमासः अपि न भवति, ल्यबादेशः अपि न भवति। अतः किं भवति, अतः जलम् अच्छं गच्छति इति योगे इति वाक्ये अच्छम् इति अव्ययं नास्ति। अतः तत्र निर्मलः अपि च स्वच्छः इति अर्थे प्रयोगः दृश्यते। अर्थात् स्वच्छं जलं वहति इत्यर्थः। अत्र अच्छ इति शब्दः जलम् इत्यस्य विशेषणं वर्तते, अच्छ इति अव्ययं नास्ति, अतः गतिसंज्ञा अपि न भवति। न श्रूयते वा? न अहम् इदानीं श्रूयते वा भगिनी? भवती श्रोतुं शक्नोति वा? ओ एवं। ओके ओके, नास्ति चिन्ता, सम्यक्। इदानीं एक्सिट् कृत्वा आगच्छामि। अत्र अच्छशब्दः यदि अव्ययं नास्ति तर्हि अच्छः इति किमर्थं न स्यात् इति मम प्रश्नः। इदानीम् अच्छः तत्र सुपः का गतिः इति इदानीं प्रश्नः अस्ति मम मनसि। अव्ययं नास्ति चेत् अच्छः इति भवेत् खलु, न तु जलम् अच्छम्। अच्छम् इति विशेषणमस्ति, अतः नपुंसकलिङ्गे अस्ति, अतः शब्दः अस्ति अच्छः अच्छम् इति एवं रीत्या विशेषणरूपेण अच्छम् अच्छा इति। यतोहि जलम् अच्छं गच्छति इत्यत्र अच्छम् इति विशेषणमस्ति खलु। भगिनी भवती यत् किमपि उक्तवती अहं न श्रुतवती। नास्ति चिन्ता, नास्ति चिन्ता। अस्तु अस्तु, तर्हि इदानीं लिङ्गशब्दः अस्ति भगिनि, अच्छः अस्ति। आमाम्, अत्र त्रिषु लिङ्गेषु अपि अस्ति। अत्र विशेषणम् अस्ति खलु, अच्छ इति शब्दः विशेषणम् अस्ति चेत् त्रिषु लिङ्गेषु अपि रूपाणि सन्ति। अत्र अच्छ इति शब्दः यदा अव्ययम् अस्ति, अभिमुखीकरणम् इत्यस्मिन् अर्थे अस्ति, तदानीं तत्र क्रियायोगे गतिसंज्ञा भवति। क्रियायोगे इत्युक्ते अत्र साक्षात् क्रिया का इति अत्र साक्षात् अत्र उक्ता वर्तते। यथा गत्यर्थकधातवः अपि च वद् धातुः, अन्ये कोऽपि धातुः नास्ति। गत्यर्थवदेषु क्रियायोगे अथवा गत्यर्थकधातुः भवतु अथवा वद् धातुः। तर्हि अच्छगत्य अच्छगम्य, अत्रापि अच्छगत्य अच्छगम्य इति रूपद्वयं लभ्यते। वद् धातोः अच्छोद्य इति एकं रूपम्। अस्तु, तर्हि इदानीम् अग्रिमं सूत्रमस्ति। किम् उषा भगिनी पठति वा? अस्तु भगिनि, सर्वे अन्य सर्वे अत्र दीयते न, वो सर्वे न करोति इति न। किं वद् अन्यधातोः विषये नास्ति, वद् एव। अस्तु अस्तु, अन्यधातुः नास्ति। अधोनुपदेशे यदि उपदेशस्य विषयः नास्ति तर्हि अधस् इति शब्दस्य क्रियायोगे गतिसंज्ञा निपातसंज्ञा च भवति। अधः इति शब्दः अस्त्यादिषु पठ्यते, सः सोनुपदेशे गतिसंज्ञः भवति। अधः इति शब्दः अस्त्यादिषु पठ्यते, सः अनुपदेशे गतिसंज्ञा भवति। उपदेशः परार्थः प्रयोगः। स्वयमेव तु यदा बुद्ध्या परामृशति तदा नास्ति उपदेशः इति सः अस्य विषयः। उपदेशः परार्थः प्रयोगः अस्तु। स्वयमेव तु यदा बुद्ध्या परामृशति तदा नास्ति उपदेशः इति सः अस्य विषयः अस्तु। केनचित् उक्तः विषयः उपदेशः इति वदामः। यदि स्वयं चिन्तयामः तर्हि सः अनुपदेशः भवति। अधस् इति शब्दः एकः सर्वनामशब्दः अस्ति।
अस्य मुखः अस्य मुख्यः क्षम्यताम् अस्य मुख्यः अर्थः भवति सः अथवा तत् न उपदेशः अनुपदेशः तस्मिन् अनुपदेश नै तत्पुरुषः अधः प्रथमान्तम् अनुपदेशे सप्तम्यन्तम् उपसर्गाः क्रियायोगे इत्यस्मात् सूत्रात् क्रियायोगे इत्यस्य अनुवृत्तिः गतिश्च इत्यस्मात् सूत्रात् गतिः इत्यस्य अनुवृत्तिः प्राग्रीश्वरानिपाताः इत्यस्य अधिकारः वर्तते इत्यतः गतिसंज्ञा निपातसंज्ञा च इत्यनयोः समुच्चयः भवति अनुवृत्तिसहितसूत्रम् अधः अनुपदेशे क्रियायोगे गतिः निपाताः अस्तु अधोनुपदेशे इति सूत्रेण गतिसंज्ञा जायते यदि उपदेशस्य विषयः नास्ति अस्ति इत्यस्य उपदेशस्य विषयः नास्ति तर्हि अधस् इति शब्दः अनुपदेशः अस्ति चेत् अथवा उपदेशः नास्ति चेत् अधस् इति शब्दस्य क्रियायोगे गतिसंज्ञा निपातसंज्ञा च भवति अधः इति शब्दः अस्त्यादिषु पठ्यते सः अनुपदेशे गतिसंज्ञा भवति ओके अधः इति शब्दः अस्त्यादिषु पठ्यते अस्त्यादिषु पठ्यते सः अनुपदेशे उपदेशविषये नास्ति गतिसंज्ञा भवति उपदेशः परार्थः उपदेशः इत्युक्ते परार्थः प्रयोगः परार्थकृते अस्ति स्वयमेव यथा बुद्ध्या परामृशति स्वयमेव यः कोऽपि चिन्तयति तदा नास्ति उपदेशः सः अस्य विषयः अस्तु केनचित् उक्तः विषयः उपदेशः यदि स्वयं चिन्तयामः तर्हि अनुपदेशः अधस् इति शब्दः एक सर्वनामशब्दः वयं जानीमः अस्य मुख्यः अर्थः भवति सः अथवा तत् इति अधस् इत्यस्य अर्थः अस्ति सः अथवा तत् न उपदेशः अनुपदेशः अस्तु अधः प्रथमान्तं सूत्रे अधः प्रथमान्तम् उपसर्गाः क्रियायोगे इत्यस्मात् क्रियायोगे इत्यस्य अनुवृत्तिः भवति अस्तु गतिश्च इत्यस्मात् सूत्रात् गतिसंज्ञा भवति प्राग्रीश्वरानिपाताः इत्यस्य अधिकारः वर्तते इत्यनेन गतिसंज्ञा निपातसंज्ञा अपि अस्ति अनुवृत्तिसहितसूत्रम् अस्ति अधः अधस् शब्दः उपदेशः नास्ति चेत् अनुपदेशे क्रियायोगे वयं जानीमः क्रियायोगे अस्ति चेत् गतिसमासः भवति कृतन्तेन सह इति गतिः निपाताः अपि भवति प्राग्रीश्वरानिपाताः इत्यनेन तथा अव्ययमपि भवति इति समीचीनं भगिनि सम्यक् अस्ति तर्हि अधस् इति शब्दः सर्वनामशब्दः अस्ति सर्वनामसंज्ञकः अस्ति अधस् शब्दस्य अभिमुखम् इत्येव अर्थः अस्ति अधस् इति शब्दस्य क्रियायोगे गतिसंज्ञा भवति निपातसंज्ञा भवति यथा उपदेशः इति अर्थः नास्ति इत्युक्ते अधस् शब्दस्य प्रयोगः स्वस्य विषये प्रयोगः अस्ति न तु अन्यस्य कृते किमपि बोधनार्थं प्रयुज्यते चेत् तदानीं तत्र गतिसंज्ञा न भवति केवलं स्वस्य कृते किमपि वदति चेत् तदानीं स्वचिन्तनं यदा भवति स्वयं चिन्तयति तदानीं तत्र अनुपदेशः अन्यस्य कृते करोति चेत् तदानीं तत्र तु उपदेशः स्वयमेव तु यदा बुद्ध्या परामृशति तदानीं नास्ति उपदेशः इत्युक्ते स्वयमेव स्वस्य मनसि तस्य बुद्ध्या चिन्तनं करोति तत्र उपदेशः नास्ति तादृशप्रसङ्गे अधस् इति शब्दस्य गतिसंज्ञा भवति समीचीनं भगिनि धन्यवादः इदानीं उपदेशशब्दस्य भिन्नार्थः दीयते किमर्थम् आद्योच्चारणम् इति नास्ति वा न तत्र तु किम् उपदेशे अजननासिके इति तत्र उपदेशः इति न तादृश उपदेशः नास्ति अनुपदेशे इति अत्र तु भिन्न अर्थः अस्ति अनुपदेशे इत्युक्ते तादृश यथा भवती वदति आद्योच्चारणं तादृशं किमपि नास्ति अत्र उपदेशः इत्युक्ते अन्यस्य कृते
बोधनम् उपदेशः अनुपदेशः यदि उपदेशः इत्यस्य आद्य उच्चारणम् इति वदति तदानीं तत्र अनुपदेशः इत्यस्य अर्थः कः यद् आद्योच्चारणं नास्ति आद्य उच्चारणं नास्ति चेत् किं कः अर्थः अहं किमपि वदामि तद् आद्य उच्चारणं नास्ति अतः तत् स्वीकरोति वा अत्र अनुपदेशे इति लौकिक अर्थः प्रायः अनुपदेशः इति लौकिक अर्थः उपदेशः अनुपदेशः इति अनुपदेशः इत्यत्र कीदृशसमासः न उपदेशः नै ओके भगिनी शब्द इत्यादिषु पठ्यते इत्यस्य अर्थं किमस्ति न वदतु न अस्ति इति आदयः अव्यय अव्यय इत्यादयः इत्यादि पदानि सन्ति खलु अस्ति इत्यादयः सर्वनामकसंज्ञकशब्देषु स्वरादिनिपातम् अव्ययम् इत्यत्र अस्ति इत्यादयः सन्ति तेषु अधस् इति शब्दः अपि पठ्यते स्वरादिनिपातम् अव्ययम् इत्यत्र अधस् इति शब्दः अपि अस्ति अस्तु धन्यवादः ओके तर्हि इदानीम् उदाहरणं वयं पश्यामः तत्र किम् अनिमा भगिनी पठति वा आम् आं भगिनि यथा अधकृत्य अथवा अधः कृत्य having acted in that manner अधकृत्य अधकृतं तेन इदं कृत्वा ततः इदं कृतम् इत्यर्थः आदौ तत्कार्यं कृत्वा पुनः द्वितीयकार्यं करोति अयम् उपदेशः नास्ति अधस् योगः अम् योगः कृत्वा अधस् इति शब्दस्य अधोनुपदेशे इत्यनेन सूत्रेण क्रियायोगे गतिसंज्ञा भवति तादृशस्य गतिसंज्ञकस्य त्वा इति कृदन्तेन सह गतिसमासः कु गतिप्रादयः इत्यनेन सूत्रेण भवति समासे नञ् पूर्वे क्तो ल्यप् इति सूत्रेण त्वा स्थाने ल्यबादेशः भवति अधस्योगः कृ योगः ल्यप् ह्रस्वस्य पिति कृति तुक् इत्यनेन ह्रस्ववर्णस्य तुगागमः भवति कृत् संज्ञके पित् प्रत्यये परे अधस्योगः कृत्य अधस् इति शब्दे सकारस्य स्थाने रुः इति आदेशः भवति ससजुषोरुः इत्यनेन सूत्रेण अधरु योगः कृत्य खरवसानयोर्विसर्जनीयः इत्यनेन सूत्रेण खरि परे पदान्तरेफस्य स्थाने विसर्गादेशः भवति अधः योगः कृत्य इदानीं कुपो कपौ च इत्यनेन सूत्रेण कवर्गे पवर्गे च परे विसर्जनीयस्य क्रमात् जिह्वामूलीयोपध्मानीयौ स्तः चकारात् विसर्जनीयश्च भवति अत्र जिह्वामूलीयादेशः भवति अधः कृत्य अथवा अधः कृत्य त्वान्तं कृतन्दं त्वातोसुन् कसुनः इत्यनेन सूत्रेण अव्ययसंज्ञकं भवति अतः तस्मात् त्वान्तात् सुबुत्पत्तिः यदा जायते तदा सुप्रत्ययस्य अव्ययात् सुपः इत्यनेन सुप्रत्ययस्य लुक् भवति तर्हि अधः कृत्य इति रूपे लभ्यते अत्र अधः शब्दस्य उपदेशार्थः नास्ति अतः तेन एकं कार्यं पूर्वं कृतं तदनन्तरं पुनः द्वितीयकार्यं करोति इति स्थितिः तस्यां स्थितौ गतिसंज्ञा भवति अधस्योगः अं कृत्वा अं कुतः आगतम् अतः कृत्वा इत्यस्य योगे द्वितीयविभक्तिः भवेत् खलु कुम्भम् ओके अस्तु कार्यं कृत्वा इति अस्तु अस्तु अधस् योगः अम् योगः कृत्वा अधस् इति शब्दस्य अधोनुपदेशे इत्यनेन गतिसंज्ञा भवति यदि गतिसंज्ञा प्राप्नोति तर्हि कुगतिप्रादयः इत्यनेन गतिसमासः भवति इदानीं त्वा इत्यस्य ल्यप् आदेशः भवति समासे नञ् पूर्वे क्तो ल्यप् इत्यनेन इदानीं ह्रस्वशब्दः अस्ति कृ अतः ह्रस्वस्य पिति कृति तुक् इत्यनेन कृत्य इति भवति इदानीम् अधस् इति शब्दः यदस्ति तस्य सकारान्तः अस्ति अतः रु इति आदेशः भवति ससजुषो रुः इत्यनेन अधरु इति भवति रूपम् इदानीं खरवसानयोर्विसर्जनीयः इत्यनेन
विसर्गः भवति रेफस्य अधः कृत्य इति भवति पुनः कुपो कपौ च इत्यनेन यतोहि कवर् कृत्य इति अस्ति द्वितीयः शब्दः अतः कवर्गे परे अस्ति अतः जिह्वामूलीयादेशः भवति अतः अधः कृत्य इति रूपं भवति विकल्पेन अधः कृत्य इत्यपि भवति यतोहि त्वान्तमस्ति त्वात् तोसुन् कसुनः इत्यनेन अव्ययसंज्ञकत्वम् अपि प्राप्नोति सुबुत्पत्तिः यदा जायते तदा अव्ययादात् सुपः इत्यनेन सुप्रत्ययस्य लुक् भवति अतः रूपद्वयम् अधः कृत्य अधः कृत्य इति समीचीनं भगिनि तत्र रूपद्वयं भवति सम्यक् अत्र कोऽपि संशयः अस्ति वा अस्मिन् विषये तर्हि अग्रिमं सूत्रं केवलं कृ एव उदाहरणमस्ति वा भगिनि तत्र कृत्य इति कृतः इत्यपि भवितुमर्हति भूधातोः उदाहरणं अत्र किम् अस्ति अधः भूय इति प्रायः भवितुमर्हति भवति वा अस्तु अधः भूय इत्युक्ते लोके तादृश उदाहरणं दृश्यते इत्युक्ते भवितुमर्हति अधः भूय इति भगिनी अधस्पदं स्वयम् अव्ययं नास्ति अत्र कारणं कि अम् इति दत्तम् अस्ति तस्य लोपः भवति सः न अधस् इति शब्दः तत्र अव्ययमेव अस्ति खलु इत्युक्ते सर्वनामशब्दः अस्ति सर्वनामशब्दः अस्ति निपातसंज्ञकः अपि अस्ति तर्हि स्वरादिनिपातम् अव्ययम् इत्यनेन अव्ययसंज्ञकः अपि अस्ति अतः अम् इत्यस्यापि अव्ययताप्सुपः इत्यनेन लुप्तः अतः अधस् इत्येव अवशिष्यते अस्तु अत्र केवलम् अवगमनार्थम् अधस् योगः अम् इति प्रदर्शितं तर्हि विभक्तेः लोपः तु भवति अव्ययात् आप्सुपः इत्यनेनैव भवति ततः अधस् इति एव अवशिष्यते अधस् योगः कृत्वा खलु ओके भगिनी अस्त्यादिषु पठ्यते इति भवत्या किमुक्तं तत्र स्वरादिनिपातम् अव्ययम् अत्र अस्त्यादिषु पठ्यते इत्युक्ते तत्र स्वरादिनिपातम् अव्ययम् इत्यस्मिन् सूत्रे अस्ति खलु स्वरादिनिपातं तत्र अस्ति इत्यपि अस्ति खलु अव्ययम् अस्ति अधस् अस्ति इति अस्ति स्वरादि अधस् अपि अस्ति खलु अधस् नास्ति अधस् अस्ति अधस् इति नास्ति वा तत्र न अहं न पश्यामि तत्र अधस् इति तत्र नास्ति वा न सर्वादिगणे एव अस्ति सर्वादिगणे न सर्वादिगणे इति वक्तुमिच्छामि तत्र किमस्ति सर्वादिगणे इत्युक्ते तत्र सर्वनामशब्दः अस्ति खलु परन्तु अस्ति इति किमर्थम् उक्तं तत्र अस्ति नास्ति वा सर्वादिगणे इत्यत्र अस्न दृश्यते वा न अस्ति न सर्वविश्व उभौ उभय डतर डतम अन्य अन्यतर इतर त्वत् त्व नेम समसीम त्वत् त्यद् तद् यद् एतद् इदम् अधस् एकद्वि युष्मदस्मद् भवतु किम् प्रायः त्यदादिगणे भवति त्यदादि इति वक्तव्यम् इत्युक्ते काशिकायामेव तत्र दत्तमस्ति अधशब्दः त्यदादिषु क्षम्यताम् अस्त्यादिषु नास्ति त्यदादिषु इति वक्तव्यं तत्र दोषः मुद्रणदोषः त्यदादिषु इति लेखनीयं त्यदादिषु पठ्यते इति लेखनीयं मुद्रणदोषः शब्दः अकारः तत्र वस्तुतः अकारः तत्र त्यक्तव्यः शब्दस्त्यदादिषु पठ्यते इति अस्ति अत्र शब्दस्त्यदादिषु पठ्यते इति
अत्र काशिकायां लिखितमस्ति इत्युक्ते शब्दः त्यदादिषु पठ्यते तावदेव समीचीनं प्रश्नः समीचीनः तत्र मुद्रणदोषः अस्ति एव समीकरोमि समयः न लब्धः तत्र परिष्करणं क्षम्यताम् ओके समीचीनं तर्हि अग्रे गच्छामः तर्हि उमा भगिनी पठति वा किञ्चित् अस्ति वा भगिनी तिरोन्तर्धौ धौ 1471 तिरोन्तर्धौ अन्तर्धौ स्थिरः इति शब्दः क्रियायोगे गतिसंज्ञा भवति अन्तर्धि नाम न गतिसंज्ञा भवति इति न गतिसंज्ञः भवति गतिसंज्ञो भवति गतिसंज्ञः भवति अन्तर्धि नाम व्यवधानं that is concealment covering इति तस्मिन् अर्थे can you make it a little bigger please is that possible so difficult to read इति तस्मिन् अर्थे स्थिरः इति शब्दः क्रियायोगे गतिसंज्ञः निपातसंज्ञः च भवति संस्कृतकोशे स्थिरः इति शब्दः अत्यन्तं महत्वपूर्णम् अव्ययशब्दः अस्ति अस्य किञ्चित् स्थूलाक्षरे बहु सम्यक् धन्यवादः गतिसंज्ञः निपात् संज्ञः च भवति संस्कृतकोशे तिरस् इति शब्दः अत्यन्तं महत्वपूर्णम् अव्ययशब्दः अस्ति अस्य मुख्यतया त्रयः अर्थाः भवन्ति अर्थदृश्यम् अन्तर्धानं हिडन् आर् औट् आफ् सैट् उपेक्षा अनादरः disrespect or contempt वक्रं पार्श्वे crookedly or aside स्थिरः प्रथमान्तं ओके स्थिरः प्रथमान्तम् अन्तर्धौ सप्तम्यन्तम् उपसर्गाः क्रियायोगे इत्यस्मात् सूत्रात् क्रियायोगे इत्यस्य अनुवृत्तिः गतिश्च इत्यस्मात् सूत्रात् गतिः इत्यस्य अनुवृत्तिः प्राग्रीश्वरान्निपाताः इत्यस्य अधिकारः वर्तते इत्यतः गतिसंज्ञा निपातसंज्ञा च इत्यनयोः समुच्चयः भवति अनुवृत्तिसहितसूत्रं स्थिरः अन्तर्धौ क्रियायोगे गतिः निपाताः तिरोन्तर्धौ 1471 अन्तर्धौ तिरः इति शब्दः क्रियायोगे गतिसंज्ञो भवति अन्तर्धि नाम व्यवधानम् स्थिरः इति शब्दः क्रियायोगे गतिसंज्ञः निपातसंज्ञः च भवति संस्कृतकोशे स्थिरः इति शब्दः अत्यन्तं महत्वपूर्णः अस्य मुख्यतया त्रयः अर्थाः भवन्ति असदृशम् अनादरः वक्रं स्थिरः प्रथमान्तं
अन्तर्धौ सप्तम्यन्तम् उपसर्गाः क्रियायोगी इत्यस्मात् सूत्रात् क्रियायोगी इत्यस्य अनुवृत्तिः गतिश्च इत्यस्मात् सूत्रात् गतिः इत्यस्य अनुवृत्तिः प्राग्रीश्वरान्निपाताः इत्यस्य अधिकारः वर्तते इत्यतः गतिसंज्ञा निपातसंज्ञा च इत्यनयोः समुच्चयः भवति अनुवृत्तिसहितसूत्रं स्थिरः अन्तर्धौ क्रियायोगे गतिः निपाताः भगिनी अवगतं वा? वक्तव्यं किम् इति चिन्तयामि। अस्तु अस्तु। स्थिरः इति शब्दस्य अन्तर्धिः इति अर्थः। स्थिरः इति शब्दस्य अन्ये अपि अर्थाः सन्ति, परन्तु अन्तर्धिः इत्यस्मिन् अर्थे क्रियायोगे संज्ञा भवति, निपातसंज्ञा च भवति। स्थिरोभूय इति प्रसिद्धः स्थिरोभूय तत् कथं भवति तस्मिन् सप्ताहे वयं द्रक्ष्यामः। तर्हि अत्र सरलमेव सूत्रं क्रियायोगे तिरस्थिति अव्ययस्य प्रतिसंज्ञा अन्तर्धौ इत्यस्मिन् अर्थे। ओके, अत्र वयं पश्यामः यद्यपि विशिष्टसूत्राणि सन्ति, परन्तु प्रत्येकं सूत्रस्य एकैकम् उदाहरणं प्रसिद्धम् उदाहरणं दीयते। कोऽपि अत्र भगिनी तिरस्कारः तिरः अत्रापि तिरस्कारः somebody is blamed not blamed actually तिरस्कारः इत्युक्ते कण्टेम्प्ट् इति अस्मिन् अर्थे अस्ति। तस्मिन् अर्थे तत्र तु गतिसंज्ञा नास्ति। अत्र तिरस्कारः अत्र धातु किं तिरः इति शब्दः, तिरस् इति शब्दः कृ धातुः। कृ धातुः। अस्तु, समीचीनमस्ति। अत्र घै प्रत्ययः अस्ति, अनादरः इत्यर्थः। तिरस् योगः कृ योगः घै, तिरस्कारः। अस्तु अस्तु, समीचीनं। तर्हि अत्र स्थगनं कुर्मः। धन्यवादः, नमस्कारः। अत्र यानि उदाहरणानि सन्ति तेषां विषये वाक्यं कथं भवति इति चिन्तयन्तु। अस्माकं प्रयोगे एतेषां पदानाम् आनयनं कथम् इति चिन्तयन्तु। यतोहि तिरो भूय इत्यादीनि पदानि तत्र प्रसिद्धानि, अलङ्कृत्य, हणेहत्य इत्यादीनि पदानि तत्र प्रसिद्धानि, अतः व्यवहारे कथम् आनेतुं शक्नुमः इति चिन्तयन्तु। अस्तु, धन्यवादः भगिनी। धन्यवादः, नमस्कारः। धन्यवादः भगिनी। धन्यवादः भगिनी। धन्यवादः भगिनी। नमस्कारः भगिनी।